श्री राजराजेश्वरी श्रीराजराजेश्वरी अष्टोत्तरशतरामवळी ॐ त्रिपुरायै नमः षोडस्यै नमः ॐ मात्रे नमः त्रक्षरायै नमः ॐ त्रितयायै नमः ॐ त्रयै नमः ॐ सुन्दर्यै नमः ॐ सुमुख्यै नमः ॐ सेव्यायै नमः ॐ सापारायणाय नमः शारदाय नमः ॐ शब्दनिलयायै नमः ॐ सागरायै नमः ॐ सरिदम्बरायै नमः ॐ सरिताम्बरायै नमः ॐ शुद्धाय नमः ॐ शुद्धतनवे नमः ॐ साध्वै नमः ॐ शिध्यानपरायणाय नमः ॐ स्वामिन्यै नमः ॐ शम्भुवनिताय नमः ॐ साम्भव्यै नमः ॐ सरस्वत्यै नमः ॐ समुद्रमधिन्यै नमः ॐ शीघ्रगामिन्यै नमः ॐ शीघ्रसिद्धिदायै नमः ॐ साधुसेव्यायै नमः ॐ साधुगम्यायै नमः ॐ साधुसन्तुष्टमानसाय नमः ॐ खट्वाङ्गधारिण्यै नमः ॐ खर्वायै नमः ॐ खड्गखर्वरधारिण्यै नमः ॐ ॐगभावरहिताय नमः ॐ षड्बर्गचारिकायै नमः ॐ ॐगायै नमः ॐ षडङ्गायै नमः ॐ षोडायै नमः ॐ षोडसवार्षिक्यै नमः ॐ क्रतुरूपाय नमः ॐ क्रतुमत्यै नमः ॐ रुभुक्षा क्रतुमण्डिताय नमः ॐ कवर्घादिपवर्घान्ताय नमः ॐ अन्तस्ताय नमः ॐ अन्तरूपिण्यै नमः ॐ आकाराय नमः ॐ आकारदहिताय नमः ॐ कालमृत्युजरापहाय नमः ॐ तन्वै नमः ॐ तत्त्वैश्वर्यै नमः ॐ तारायै नमः ॐ त्रिवय नमः ॐ ज्ञानरूपिण्यै नमः ॐ काळ्यै नमः ॐ कराळ्यै नमः ॐ कामेश्यै नमः ॐ छायायै नमः ॐ सञध्याय नमः ॐ अरुन्धत्यै नमः ॐ निर्विकल्पायै नमः ॐ महावेगायै नमः ॐ महोत्साहाय नमः ॐ महोधर्ये नमः ॐ मेघायै नमः ॐ बलकायै नमः ॐ विमलायै नमः ॐ विमलज्ञानदायिन्यै नमः ॐ गौर्ये नमः ॐ वसुन्धराय नमः ॐ गोप्त्र्यै नमः ॐ गवां पतिनिवेषितायै नमः ॐ भगङ्गायै नमः ॐ भगरूपायै नमः ॐ भक्तिभावपरायणायै नमः ॐ छिन्नमस्ताय नमः ॐ महाधूमायै नमः ॐ धूम्रविभूषणाय नमः ॐ धर्मकर्मादिरहिताय नमः धर्मकर्मपारायणायै नमः ॐ सीताय नमः ॐ मातङ्गिन्यै नमः ॐ मेधायै नमः ॐ मधुदैत्यविनाशिन्यै नमः ॐ भैरव्यै नमः ॐ भुवनायै नमः ॐ मात्रे नमः ॐ अभयदायै नमः ॐ भव नमः ॐ भावुकायै नमः ॐ बगलायै नमः ॐ कृत्यायै नमः ॐ बलायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ रोहिण्यै नमः ॐ रेवत्यै नमः ॐ रम्यायै नमः ॐ रम्भाय नमः ॐ रावणन्दिताय नमः ॐ सतयज्ञमयायै नमः ॐ सत्वायै नमः ॐ शत्रुत्कवरप्रधाय नमः ॐ शतचन्द्रानयाय नमः ॐ देव्यै नमः ॐ सहस्रादित्यसन्निभायै नमः ॐ सोमसूर्याग्निनयनाय नमः ॐ व्याघ्रचर्माभरावृताय नमः ॐ अर्धिन्दुधारिण्यै नमः ॐ मय नमः मदिराय नमः ॐ मदिरे नमः इति देवी अष्टोत्तरशतनामावली सम्पूर्णम्